कालिके न मानयति कश्चन सशस्तशबकाः सुभदरीकाङ्गाम्बि लवासिनीम् खड्गम् चक्रगदेषु चापपरिगान् शूलम् भुषण्डीयम् शिरः शङ्खम् वसन्दधतीम् करैस्त्रिनयनाम् सर्वाङ्गभूषावृताम् नीलाश्मद्युतिमास्य पाददशकाम् सेवे महाकालिकाम् यामस्तौत्स्वपिते हरो कमलजो हन्तम् मधुम् कैटभम् गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। सद्गुरु साईनाथ देवताभ्यो नमः। सायं पूजार्थे विलेपनार्थे दिव्यचन्दनं समर्पयामि। श्रीखण्डं चन्दनं दिव्यं गण्डाढ्यं सुमनोहरं विलेपनं सुरश्रेष्ठ चन्दनं प्रतिगृह्यताम्। चन्दनस्योपरि अक्षरान् समर्पयामि। अक्षन्नमी मदन्दह्यवप्रिया अधोगत अस्तोगत स्वभावान् भोग्विप्रा नाविष्ठयामति जोजान्विन्द्रते हरि। अक्षरान् समर्पयामि। अहिरिव भोगैः पर्येति बाहुञ्जाय हेतिम् परिबाधमानः हस्तगणोद्विषपाद्वयोनाद्विषवान् पुमाद्पुमाद्गुसम् परिपातु विषपतः। हरिद्रादिकुङ्कुमम् सकलसौभाग्यद्रव्यम् समर्पयामि। माल्यादीनि सुगन्धीनि मालत्यादीनि वै प्रभो मया ऋतानि पूजार्थम् पुष्पाणि प्रतिगृह्यताम्। ऋतुकालोद्भव पुष्पम् समर्पयामि। सायङ्काले उपहार नैवेद्यम् निवेदयामि।